अथ षष्ठोऽध्यायः। श्रीशुक उवाच। विरूपः केतुमाञ्छम्भुरम्बुरीशसुतास्त्रयः। विरूपात् प्रसदस्योऽभूत् तत्पुत्रस्तु रथितरः। रथितरस्य प्रजस्य भार्यायां तन्तवेथितः। अङ्गिरा जनयामास ब्रह्मवर्चस्विनः सुतान्। एते क्षेत्रिप्रसूता वै पुनस्त्वाङ्गिरसा स्मृताः। रथितराणां प्रवराः शत्रुपीता द्विजातयः। चौतस्तु मनोर्जज्ञे इक्ष्वाकुर्घ्राणतः सुतः। तस्य पुत्र शतज्येष्ठा विकुक्षी निमिदण्डकाः। तेषां पुरस्तादभवन् आर्यावर्ते नृपानृप। 25 पश्चाच्च त्रयो मध्ये परिण्यतः। स एकदाष्टिकाश्राद्धे इक्ष्वाकुः सुतमादिशत्। मांसमानीयतां मेध्यं विकुक्षे गच्छमाचिरम्। तथेति स वनं गत्वा मृगान् हत्वा क्रियार्हणान्। शान्तो बुभुक्षितो वीरः शशंचादिदपस्मृतिः। शेषं निवेदयामास पितृतेन च तद्गुरुः। चोदितः प्रोक्षणायाः दुष्टोमेतदकर्मकम्। ज्ञात्वा पुत्रस्य तत्कर्म गुरुणा भीतं नृपः। देशान्निसारयामास सुतं त्यक्त्य विधिं रुषा। स तु विप्रेण संवादं जापिकेन समाचरन्। त्यक्त्वा कलेवरं योगी सप्तेनावापयत्परं। पितर्युपरतेभ्येत्य विकुक्षिः पृथिवीमिमां। शासदीजे हरिं यज्ञैः शशाद इति विश्रुतः। पुरञ्जयस्तस्य सुत इन्द्रवाह इति ऋतः। ककुत्स इति चाप्युक्तः शृणु नामानि कर्मभिः। कृतान्ते आसीत् समरो देवानां सहितान्वैः। पाशनिग्राहुव्रतो वीरो देवैः दैत्यपराजितैः। वचनाद्देव देवस्य विष्णोर्विश्वात्मनः प्रभोः। वाहनत्वैवृतस्तस्य बभूवेन्द्रो महावृषः। स सन्नद्धो धनुर्दिव्यम् आदाय विशिखाञ्चितान्। स्तूयमानः समारुह्य युयुत्सुः ककुदि स्थितः। तेजसाप्यायितो विष्णोः पुरुषस्य परात्मनः। प्रतीच्यां दिशि दैत्यानां न्यरुडत्रिदशैः पुरम्। तैस्तस्य चाभूत्प्रधनं तुमुलं लोमहर्षणम्। यमाय भल्लैरनयत् दैत्यान्येभिर्ययुर्मृधे। तस्य सोपाताभिमुखं युगान्ताग्निमिवोल्बणम्। विसृज्य दुद्रुवुर्दैत्या हन्यमानाः स्वमालयम्। जित्वा पुरं धनं सर्वं सश्रीकं वज्रपाणये। प्रत्ययच्छः स राजर्षि रीतिनामभिराहृतः। पुरञ्जयस्य पुत्रोऽभूत् अनेनास्तस्सुतः पृथुः। विश्वरन्ध्रस्ततश्चन्द्रो यवनाश्वश्च तत्सुतः। श्रावस्तस्तत्सुतो येन श्रावस्ते निर्ममे पुरी। बृहदस्वस्तु श्रावस्तिस्ततः कुवलयाश्वकः। यः प्रियार्थो मुतङ्कस्य दुन्दुनामासुरं बली। सुतानामेकविंशत्या सहस्रैरहिनद्व्रतः। दुन्दुमार इति ख्यातस्तत्सुतास्ते च जज्ज्वलुः। दुन्दुर्मुखाग्निना सर्वे त्रय एवावशेषिताः। दृढास्वः कपिलाश्वश्च भद्राश्व इति भारत। द्रोणाश्वपुत्रो हर्यश्वो निकुम्भस्तत्सुतः स्मृतः। वरहडाश्वो निकुम्भस्य कृशाश्वोऽथास्य सेनजित्। यवनाश्वो भवत्तस्य सोनपत्यो वनं गतः। भार्या शतेन निर्वीर्णा ऋषियोऽस्य कृपालवः। स्त्रीं स्म वर्तयाञ्चक्रुः ऐन्द्रीं ते सुसमाहिताः। राजा तद्यज्ञसदनं
प्रविष्टो निशितर्षितः दृष्ट्वा शयानान् विप्रांस्तान् पपौ मन्त्रजलं स्वयम् उत्थितास्तेन शाम्याथ व्योदकं कलशं प्रभो पप्रच्छो कस्य कर्मेदं पीतं पुंसवनं जलम् राज्ञा पीतं विदित्वाथ ईश्वरप्रहितेन ते ईश्वराय नमश्चक्रु रवो दैवबलं बलम् ततः काले उपावृत्य कुक्षिं निर्भित्य दक्षिणं यमुना स्वस्य तनयस् चक्रवर्ती जजानः कं धास्यति कुमारोऽयं स्तन्यं रोरूयते भृशं मां धाता वत्समारोदि ऋतेन्द्रो देशिनी मदात् न ममारः पिता तस्य विप्रो देव प्रसादतः यमुनासोऽथ तत्रैव तपसा सिद्धिमन्वगात् प्रसद्दस्यो ऋतीन्द्रोऽङ्ग विदधे नाम तस्य वै यस्मात्र सन्ति युद्विघ्ना दस्य वो राविणादयः यौवनासोऽथ मान्धाता चक्रवर्त्यवने प्रभुः सप्तद्वीपवतीमेकः शशासाच्युत तेजसा ईजे च यज्ञं क्रतुभिः रात्मविद्भूरि दक्षिणैः सर्वो देवमयं देवं सर्वात्मकमतीन्द्रियं द्रव्यं मन्त्रो विधेयज्ञो यजमानस्तथर्द्विजः धर्मो देशश्च कालश्च सर्वमेतत् यदात्मकं यावत् सूर्योदयति स्म यावच्च प्रतितिष्ठति सर्वं तद् यौवनाश्वस्य मान्धातुः क्षेत्रमुच्यते शशबिन्दोर्दुहितरी बिन्दुमत्यामधान्नृपः पुरुकुत्संवरीसं मुचुकुन्दं च योगिनं तेषां स्वसारः 50 सौभरिं बभ्रिरेपतिं यमुनान्तरे जले मग्नस्तप्यमानः परं तपः निर्वृतिं मीने राजस्य वीक्ष्य मैथुनधर्मिणः जातस्पृहो नृपं विप्रः कन्यामेकामयाचत सोऽप्याह गृहतां ब्रह्मन् कामं कन्या स्वयंवरे स विचिन्त्या प्रियं स्त्रीणां जर्ढोऽयमसम्मतः बलिफलित एजत्क इत्यहं प्रत्युदाह्यतः साधयिष्ये तथात्मानं सुरस्त्रीणामपीप्सितं किं पुनर्मनुजेन्द्राणामिति व्यवसितः प्रभुः मुनिः प्रवेशितः छत्रा कन्यान्तः पुरमृद्धिमत् व्रतश्च राजकन्याभिरेकः 50 वरः तासां कलिरभूद्भूयांस्तदर्थे पोह्य सौहृदं ममानुरूपो नायं वा इति तद्गतचेतसाम् स वै व्रजस्ताभिरपारणीय तपः श्रियानर्घ्यपरिच्छदेषु ग्रहेषु नानोपि वनामिलाम्भः सरस्सु सौगन्धिककाननेषु महार्हशय्यासनवस्त्रभूषणो स्नानानुलेपाभ्यवहारमाल्यकैः सोऽलङ्कृतस्त्रीपुरुषेषु नित्यदा रेमेनुगायद्विजभृङ्गवन्दिषु यद्गार्हस्थ्यं तु संवीक्ष्य सप्तद्वीपवतीपतिः विस्मितः स्तम्भमजः सार्वभौमश्रियान्वितम् एवं गृहे स्वभिरतो विषयान् विविधैः सुखैः सेवमानो न चातुस्य दाज्यस्तोकैरिवानलः स कदाचिदुपासीन आत्मापहिनवमात्मनः ददर्श वः व्रजाचार्यो मीनसङ्गिसमुत्थितम् अहो इमं पश्यति मे विनाशं तपस्विनः सच्चरितव्रतस्य अन्तर्जले वारिचरप्रसङ्गात् प्रत्यावितं ब्रह्मचिरं धृतं यत् सङ्गं त्यजेत् मिथुनव्रतिनां मुमुक्षुः सर्वात्मना न विसृजेत् बहिरिन्द्रियाणि एकश्चरन् रहसि चित्तमनन्त ईशे युञ्जीत तद्व्रतिषु साधुषु चेत् प्रसङ्गः एकस्तपस्व्यः मथाम्बसि मत्स्यसङ्गात् 50 पंचसहस्रसर्गः नान्तं व्रजाम्युभयकृत्य मनोरथानां मायागुणैर्हतिमतिर्विषयेऽर्थभावः एवं वसन् गृहे कालं विरक्तो न्यासमास्थितः वनं जगामानुययुस्
तत्पत्न्यः पतिदेवताः तत्र तप्त्वा तपस्तीक्ष्णमात्मकर्षणमात्मवान् सहैवाग्निभिरात्मानं युयोज परमात्मनि ताः स्वपत्युर्महाराज निरीक्ष्याध्यात्मिकीं गतिम् अन्वीयुस्तत्प्रभावेण अग्निं शान्तमिवाचसः। जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे सौभर्याख्याने षष्ठोऽध्यायः। श्रीकृष्णार्पणमस्तु।